प्रपन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतुं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राब्जमित्रम् भजे रामरम्भावनी नित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासम् भजे लक्ष्मणप्राणरक्षाधिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामानि सम्प्राप्तलक्ष्यम् कराळाट्टहासं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घम् वियद्व्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामदूतम् छलद्वालघातं भ्रमश्चक्रवाहं कठोराट्टहासं प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषं समारोशिलावृष्टिमुग्रा खगानां गणानां सुराणां च मार्गे नटन्तं महान्तं हनुमन्तमीडे घनद्रत्नजं भारिदं बोडिधारा घनदन्तनिर्धूतकालोग्रदन्तम् पदाघातभीताब्धिभूताधिवासं रणोक्षोणिताक्षं भजे पिङ्गळाक्षम् महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडा हरन्त्याशुते पादपद्मानुरक्ता नमस्ते कपिश्रेष्ठ रामप्रियाय सुधा सिन्धुमुल्लङ्घ्य नाकप्रदीप्ता सुधा चौषधीस्था प्रगुप्तप्रभावा क्षणे द्रोणशैलस्य पृष्ठे प्ररूढाः त्वया वायुसूनोऽखिलानीयदग्धाः समुद्रं तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्घास्तुतो मर्त्यसङ्घैः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेव सीतातिशोकापहारी महायोगिनो ब्रह्मरुद्याद्यो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशैर्नित्यमेव प्रसीद प्रभो मारुते ते नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते पराभूतसूर्याय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्थरात्रेऽपि मर्त्यः
पठन् भक्तियुक्तः प्रमुक्ताघजालः नमः सर्वदा रामभक्तिं प्रयाति।